समर्पयामि धूपमाग्रापयामि धूपं दर्शयामि ओम वनस्पतिसमुद्भूतो गन्धोदतममात्रं सर्वदेवानां धूपोऽयं प्रतीदहितं सामर्पयामि ओम धूपदिकर्मजोरन्वास्तां धूपदिकान् धूपं धूपमहदेवानं धूपमाग्रापयामि धूपं दर्शयामि धूपान्तशुद्ध आत्मजलं समर्पयामि प्रत्यक्षदीपं दर्शयामि चंद्रमा वृषदक्षो सूर्यो श्रोत्राद्वैषि प्राणस्य मुखादग्निरजयत एकहार्ति दीपं दर्शयामि नारिकेलफल नैवेद्यम् ओम जाह बलिनीर्झाफलास्पुष्णे बृहस्पतिर्स्मुञ्चन्त्वग्निहतः ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा आमेदकुं हरे प्रजनं वेस्तु वीरकुं तवं दस्तये आत्मतर्वितं लोकजन्यं बहुलां मे करोदन्नं वैरे तस्मात् दत्ता मंगलं गोत्रेन्द्राय महादेवाय प्राणे चक्रवर्तोधरोधाय सर्वभौमाय मंगलं मोदे प्रपूरगौरवमावतारं हृदयदाय पुण्यनहाय सदानन्दं न्यायन्ते भवं भवानि नैनं नमामि आराधित्यं समर्पयामि आराधित्यान्ते आत्मजलं समर्पयामि जलेन शीतलीकरणं पुष्पैः वन्दनं तत्पुरुषाय विद्महे महादेव तन्नो प्रचोदयात् विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणो मे सदाशिवोऽहम् ओम राजाधिराजाय विषयसायने नमो वयं वै श्रवणाय विद्महे समे कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम स्वस्ते साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठं राज्य महाराज माधिपत्यं समुद्रप्रियाय सर्वसर्ववायुषान् धाता वराधात प्रतिवेशमुद्रपर्यन्ताय एकराणि श्लोको विनीतं वर्धः परिवेष्ठानवर्धस्याव संग्रहे आविदस्य कामप्रे विश्वे देवासवान्ते ओम विश्वदक्षिणीर्त विश्वतो मुखो विश्वदस्वादा संबाहुव्यन्दमति संवदद्रैढ्यावा भूमे जनयन् देव एकः यानि जानि च पापानि जन्मानि कृतानि च तन्नर्भयावदेवते पापोऽहं पापकृमहं पापात्मपाप सम्भवे अन्यथा श्रवणमस्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरात्मदेव दीक्षा प्रगुणस्करुणस्करं समर्पयामि लोकाः समस्ताः सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु बोल विघ्नेश्वर भगवान की अम्बे माता की भोला शंकर भगवान की आदि पराशक्ति श्री माता की चांद महाकाली माता की दुर्गा माता की श्री माता की सुवर्ण मंत्र पुष्पं समर्पयामि पांडुरंगा पांडवा रंगा रंगा आडवा पांडुरंगा पांडवा पांडुरंगा पांडवा रंगा रंगा आडवा पांडुरंगा पांडवा पांडुरंगा पांडवा रंगा रंगा आडवा निर्मला कोवेలలో వెంకన్న స్వామియే నిర్మలా కోవెలలో వెంకన్న స్వామియే నీ చలని చూపులే మాకు అండగా నీ చలని చూపులే మాకు దీవెనా నీ చలని చూపులే
నీ చల్లని చూపులే మాకు దీవెన నీ చల్లని చూపులే మాకు రక్షణ ఆడవా పాండురంగ పాడవా